Pangtih pangto yajna yajna pangtih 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 pangto yajna pangto yajna yajna pangtih pangto yajna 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 pangtih pangto yajna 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 yaiva yajna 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 yaiva yajna yajna yaiva name name yajna yajna yaivainam evainam भवयति भवयत्येन मे वैरवैनं भवयति भवयत्येन मेनं भवयति षड्भिः षड्भिः भवयत्येन मेनं भवयति षड्भिः भवयति षड्भिः षड्भिः भवयति भवयति षड्भिः भवयति भवयति षड्भिः भवयति भवयति षड्भिः भवयति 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 षड्भिः षड्भिः भवयति षट् षट् भवयति षड्भिः षड्भिः भवयति षटे षड्भिः षड्भिः षट् षट् भवयति भवयति षट्पै वै षट् भवयति भवयति षट्पै षट्पै वै षट् षट् वारत वरत भो वै षट् षट् वारतः भारत भो वै भारत भरतुभिरतुभिरत भो वै भारत भरतुभिः भरतुभिरे वै वर्तुभिरत वर्तुभिरे वै वर्तुभिरतुभिरे वै नमे नमे वर्तुभिरतुभिरे वैनं नमे नमे वै वैनं भवयति भवयत्येन मे वै वैनं भवयति येनं भवयति भवयत्येन मेनं भवयति सप्तभिः सप्तभिः भवयत्येन मेनं भवयति सप्तभिः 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 भवयति भवयति सप्तभिः भवयति भवयति सप्तभिः भवयति भवयति सप्तभिः भवयति सप्तभिः भवयति भवयति सप्तभिः सप्तभिः भवयति सप्त सप्त भवयति सप्तभिः सप्तभिः भवयति सप्त सप्तभिरिति सप्तभिः भवयति सप्त सप्त भवयति भवयति सप्त छन्दागुंसि छन्दागुंसि सप्त भवयति भवयति सप्त छन्दागुंसि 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 सप्त सप्त छन्दागुंसि छन्दोभिश्छन्दोभिश्छन्दागुंसि सप्त सप्त छन्दागुंसि छन्दोभिः छन्दागुंसि छन्दोभिश्छन्दोभिश्छन्दागुंसि छन्दागुंसि छन्दोभिरेवैव छन्दोभिः छन्दागुंसि छन्दागुंसि छन्दोभिरेव छन्दोभिरेवैव छन्दोभिश्छन्दोभिरेवैनमेनमेव छन्दोभिश्छन्दोभिरेवैनं छन्दोभिरिति छन्दः वैनमेनमेवैवैनं भवयति भवयत्येन मे वै वैनं भवयति येनं भवयति भवयत्येन मेनं भवयति नवभिर्नवभिः भवयत्येन मेनं भवयति नवभिः नवभिर्नवभिः भवयति भवयति नवभिः भवयति भवयति नवभिः भवयति भवयति नवभिः भवयति नवभिः भवयति भवयति नवभिर्नवभिः भवयति नव नव भवयति नवभिर्नवभिः भवयति नवभिरिति नवभिः भवयति नव नव भवयति भवयति नव वै वै नव भवयति भवयति नव वै नव नव वै पुरुषे पुरुषे वै नव नव वै पुरुषे वै पुरुषे पुरुषे वै वै पुरुषे प्राणाः प्राणाः पुरुषे वै वै पुरुषे प्राणाः पुरुषे प्राणाः प्राणाः पुरुषे पुरुषे प्राणाः सप्राणः सप्राणं प्राणाः पुरुषे पुरुषे प्राणाः सप्राणं प्राणाः सप्राणको सप्राणं प्राणाः प्राणाः सप्राणमेवैव सप्राणं प्राणाः प्राणाः सप्राणमेव प्राणा इति प्राणा सप्राणमेवैव सप्राणको सप्राणमेवैनमेनमेव सप्राणको सप्राणमेवैनं सप्राणमिति स प्राणम् एवैनमेनमेवैवैनं भवयति भवयत्येनमेवैवैनं भवयति भवयति भवयत्येन मेनं भवयत्येकविंशत्यैकविंशत्या भवयत्येन मेनं भवयत्येकविंशत्या भवयत्येकविंशत्यैकविंशत्या भवयति भवयत्येकविंशत्या भवयति भवयत्येकविंशत्या भवयति भवयत्येकविंशत्या भवयति एकविंशत्या भवयति भवयत्येकविंशत्यैकविंशत्या भवयति दश दश भवयत्येकविंशत्यैकविंशत्या भवयति दश एकविंशत्येकाविंशत्या दश दश भवयति भवयति दश हस्त्या हस्त्या दश भवयति भवयति दश हस्त्या दश हस्त्या हस्त्या दश दश हस्त्या अंगुलयो अंगुलयो हस्त्या दश दश हस्त्या अंगुलयः अंगुलयो अंगुलयो हस्त्या हस्त्या अंगुलयो दश दश अंगुलयो हस्त्या हस्त्या अंगुलयो दश अंगुलयो दश दश अंगुलयो अंगुलयो दशवत्या पत्या दश अंगुलयो अंगुलयो दशवत्या पद्या दश दश पद्या आत्मात्मा पद्या दश दश पद्या आत्मा आत्मात्मावत्या पद्या आत्मैकविंश एकविंश आत्मावत्या पद्या आत्मैकविंशः आत्मैकविंश एकविंश आत्मा